पत्नीमो वयमञ्जलिं प्रतिदिनं बन्धच्छिदे देहिनां कन्दर्पागमतन्त्रमूलगुरवे कल्याणकेली भुवे कामाक्ष्या घनसारपुञ्जरजसे कामद्रुहश्चक्षुषा मन्दारस्तबकप्रभामदमुषे मन्दस्मितज्योतिषे सद्रीचे नवमल्लिका सुमनसा नासाग्रमुक्ता मणेः आचार्याय मृणालकाण्डमघसा नैसर्गिकाय द्विषे स्वर्धुन्यासगयुध्वने हिमरुचेः अर्धासनाद्यासिने कामाक्ष्या स्मितमञ्जरी धवलिम अद्वैताय तस्मै नमः कर्पूरद्युतिचातुरीम् अतितराम् अल्पीयसीं कुर्वती दौर्भाग्योदयमेव संविदधति दौशाकरीणां त्विषां क्षुल्लानेव मनोज्ञमल्लिनिकरान् फुल्लानपि व्यञ्जति कामाक्ष्या मृदुलस्मितां शूलहरी कामप्रसूरस्तु मे या पीनस्तनमण्डलोपरिलसत् कर्पूरलेपायते या नीलेक्षणरात्रिकान्तिततिषु ज्योत्स्ना प्ररोहायते या सौन्दर्यधुनीतरङ्गततिषु व्यालोलहंसायते कामाक्ष्या शिशिरीकरोतु हृदयं सा मे स्मितप्राचुरी येषां गच्छति पूर्वपक्षसरणिं कौमुद्वतश्वेतिमा येषां सन्ततमारुरुक्षति तुला कक्ष्यां शरच्चन्द्रमाः येषामिच्छति कम्बुरप्यसुलभाम् अन्ते वसत्प्रक्रियां कामाक्ष्या ममतां हरन्तु ममते हासद्विषमङ्कुराः आशासीमसु सन्ततं विदधति नैषाकरीं व्याक्रियां काशानामभिमानभङ्गकलना कौशल्यमाबिभ्रति ईशानेन विलोकिता सकुतुकं कामाक्षि ते कल्मष क्लेशापायकरी चकास्ति लहरी मन्दस्मितज्योतिषम् आरूढस्य समुन्नतस्तनतटी साम्राज्यसिंहासनं कन्दर्पस्य विभो जगत्त्रयजय प्राकट्यमुद्रानिधेः यस्य श्यामरचातुरीं कलयते रश्मिच्चटा चञ्चला सा मन्दस्मितमञ्जरी भवतु नः कामाय कामाक्षि ते शम्भोर्या परिरम्भसम्भ्रमविधौ नैर्मल्यसीमानिधिः गैर्वाणीवतरङ्गिणी कृतमृदु स्यन्दां कलिन्दात्मजां कल्माषीकुरुते कलङ्कसुषमां कण्ठस्थलीचुम्बिनीं कामाक्ष्या स्मितकन्दली भवतु नः कल्याणसन्दोहिनी जेतुं हारलतामिव स्तनतटीं सञ्जग्मुषी सन्ततं गन्तुं निर्मलतामिव द्विगुणितां मग्ना कृपा स्रोतसी
लब्धुं विस्मयनीयतामिव हरं रागाकुलं कुर्वती मञ्जुस्ते स्मितमञ्जरी भवभयं मत्स्नातु कामाक्षि मे श्वेतापि प्रकटं निशाकररुचां मालिन्यमातन्वती शीतापि स्मरपावकं पशुपतेः सन्दुक्षयन्ती सदा स्वाभाव्यात् अधराश्रितापि नमताम् उच्चैर्दिशन्ती गतिं कामाक्षी स्फुटमन्तरा स्फुरतु नः त्वन्मन्दहासप्रभा तत्र श्रीसरसी जले तरलित ब्रूवल्लिकल्लोलिते कालिं नादधती कटाक्षजनुषा माधुव्रतिं व्यापृतिं निर्निद्रामलपुण्डरीककुहना पाण्डित्यमाबिभ्रति कामाक्ष्या स्मितचातुरी मम मनः कातर्यमुन्मूलये नित्यं बाधितबन्धुजीवमधरं मैत्रीजुषं पल्लवैः शुद्धस्य द्विजमण्डलस्य च तिरस्कर्तारमप्याश्रिता या वै मल्यवती सदैव नमतां चेतः पुनीतेतरां कामाक्ष्या हृदयं प्रसादयतु मे सा मन्दहासप्रभा दृह्यन्ती तमसे मुहुः कुमुदिनी साहाय्यमाबिभ्रति यान्ति चन्द्रकिशोरशेखरवपुः सौधाङ्गणे प्रेङ्खणं ज्ञानाम्बोनिधिवीचिकां सुमनसां कूलङ्कषां कुर्वती कामाक्ष्या स्मितकौमुदी हरतु मे संसारतापोदयम् काश्मीरद्रवधातुकर्दमरुचा कल्माषतां बिभ्रति हंसौघैरिव कुर्वती परिचितिं हारीकृतैर्मौक्तिकैः वक्षोजन्मतुषारशैलकटके सञ्चारमातन्वती कामाक्ष्या मृदुलस्मितद्युतिमयी भागीरथी भासते कम्बोर्वंशपरम्परा इव कृपा सन्तानवल्ली भुवः सम्फुल्लस्तबका इव प्रसुमरा मूर्तः प्रसादा इव वाक्पीयूषकणा इव त्रिपथगा पर्यायभेदा इव भ्राजन्ते तव मन्दहासकिरणाः काञ्चीपुरी नायिके वक्षोजे घनसारपत्ररचना भङ्गी सपत्नायिता कंठे मौक्तिकहारयष्टिकिरण व्यापारमुद्रायिता ओष्ठश्रीनिकुरुम्बपल्लवपुटे प्रेङ्खत्प्रसूनायिता कामाक्षी स्फुरतां मदीयहृदये त्वन्मन्दहासप्रभा येषां बिन्दुरिवोपरि प्रचलितः नासाग्रमुक्तामणिः येषां दीन इवादिकण्ठमयते हारः करालम्बनं येषां बन्धुरिवोष्टयोररुणिमा धत्ते स्वयं रञ्जनं कामाक्ष्यः प्रभवन्तु ते मम शिव
उल्लासाय हासाङ्कुरः या जाट्याम्बुनिधिं क्षिणोति भजतां वैरायते कैरवैः नित्यं या नियमेन याचयत ते कर्तुं त्रिनेत्रोत्सवं बिम्बं चान्द्रमसं च वञ्चयति या गर्वेण सा तादृशी कामाक्षी स्मितमञ्जरी तव कथं ज्योत्स्नेत्यसौ कीर्त्यते आरूढारभसात्पुरः पुररिपोः आश्लेषणोपक्रमे या ते मातरुपैति दिव्यतटिनी शङ्काकरी तत्क्षणम् ओष्ठं वेपयति भ्रुवौ कुटिलयति आनम्रयत्याननं तां वन्दे मृदुहासपूरसुषमाम् एकाम्रनाथप्रिये वक्त्रेन्दोस्तव चन्द्रिका स्मितततिः वल्गुस्फुरन्ति सतां स्याच्चेद्युक्तमिदं चकोरमनसां कामाक्षि कौतूहलम् एतच्चित्रमहर्निशं यदधिकां येषा रुचिं गाहते बिम्बोष्टद्युमणि प्रभास्वपि च यत् बिम्बोकमालम्बते सादृश्यं कलशाम्बुदेर्वहति यत् कामाक्षि मन्दस्मितं शोभाम् ओष्ठरुचाम्बविद्रुमभवाम् एतद्भिदां ब्रूमहे एकस्मादुदितं पुरा किल पपौ शर्वः पुराणः पुमान् एतन्मद्य समुद्भवं रसयते माधुर्यरूपं रसम् उत्तुङ्गस्तनकुम्भशैलकटके विस्तारिकस्तूरिका पत्रश्रीजुषि चञ्चला स्मितरुचः कामाक्षि ते कोमलाः सन्ध्यादीदितिरञ्जिता इव मुहुः सान्द्राधरज्योतिषा व्यालोलामलशारदा भ्रशकल व्यापारमातन्वते क्षीरं दूरत एव तिष्ठतु कथं वैमल्यमात्रादिदं मातस्ते सह पाठभीतिमयतां मन्दस्मितैर्मञ्जुळैः किं चेयं तु विदास्ति दोघनवशात् एकं तु सञ्जायते कामाक्षि स्वयमर्थितं प्रणमताम् अन्यत्तु दोदुह्यते कर्पूरैरमृतैर्जगज्जननि ते कामाक्षि चन्द्रातपैः मुक्ताहारगुणैर्मृणालवलयैः मुग्धस्मितश्रीरियं श्रीकाञ्चीपुरनायिके समतया संस्तूयते सज्जनैः तत्तादृङ्मम तापशान्तिविधये किं देवि मन्दायते मध्ये गर्भितमञ्जुवाक्यलहरी माध्वीझरी शीतला मन्दारस्तबकायते जननि ते मन्दस्मितांशुच्छटा यस्या वर्धयितुं मुहुर्विकसनं कामाक्षि कामदृगः वल्गुर्वीक्षणविभ्रमव्यतिकरः वासन्तमासायते बिम्बोष्टद्युतिपुञ्जरञ्जितरुचिः त्वन्मन्दहासच्छटा
कल्याणं गिरिसार्वभौमतनये कल्लोलयत्वाशु मे फुल्लन्मल्लिपिनद्दहल्लकमयी मालेवया पेशला श्रीकाञ्चीश्वरि मारमर्दितुः उरो मध्ये मुहुर्लम्बते बिभ्राणा शरदभ्रविभ्रमदशां विद्योतमानाप्यसौ कामाक्षी स्मितमञ्जरी किरति ते कारुण्यधारारसम् आश्चर्यं शिशिरी करोति जगदीश चालोक्य चैनामहो कामं खेलति नीलकण्ठहृदयं कौतूहलान्दोलितम् प्रेङ्कत्प्रौढकटाक्षकुञ्जकुहरेषु अत्यच्च गुच्छायितं वक्त्रेन्दुच्च विसिन्धुवीचिनिचये फेनप्रतानायितं नैरन्तर्यविजृम्भितस्तनतटे नैचोलपट्टायितं कालुष्यं कबलीकरोतु मम ते कामाक्षि मन्दस्मितम् पीयूषं तव मन्तरस्मितमिति व्यर्थैव सापप्रथा कामाक्षी ध्रुवमीदृशं यदि भवेत् एतत् कथं वा शिवे मन्दारस्य कथालवं न सगते मथ्नाति मन्दाकिनी इन्दुं निन्दति कीर्तितेऽपि कलशी पाथोऽधिमीष्यायते विश्वेषां नयनोत्सवं वितनुतां विद्योततां चन्द्रमाः विख्यातो मदनान्तकेन मुकुटी मध्ये च सम्मान्यताम् आह किं जातमनेन हाससुषमाम् आलोक्य कामाक्षि ते कालङ्कीमवलम्बते खलु दशां कल्माषहीनोऽप्यसौ चेतशीतलयन्तु नः पशुपतेः आनन्दजीवातवः नम्राणां नयनाद्वसीमसु शरच्चन्द्रातपोपक्रमाः संसाराख्यसरोरुहा करखली कारे तुषारोत्कराः कामाक्षी स्मर कीर्तिबीजनिकराः त्वन्मन्दहासाङ्कुराः कर्मौगाख्यतमः कचाकचिकरान् कामाक्षि सञ्चिन्तये त्वन्मन्दस्मितरोचिषां त्रिभुवन क्षेमङ्करानङ्कुरान् ये वक्त्रं शिशिरश्रियो विकसितं चन्द्रातपाम्भोरुह द्वेषोद्दोषणचातुरीम् इव तिरस्कर्तुं परिष्कुर्वते कुर्युर्नः कुलशैलराजतनये कूलङ्कषं मङ्गलं कुन्दस्पर्धनचुञ्चवस्तव शिवे मन्दस्मितप्रक्रमाः ये कामाक्षि समस्तसाक्षिनयनं सन्तोषयन्तीश्वरं कर्पूरप्रकरा इव प्रसुमराः पुंसामसाधारणाः कम्रेण स्नपयस्व कर्मकुहना चोरेण मारागम व्याख्याशिक्षणदीक्षितेन विदुषाम् अक्षीणलक्ष्मीपुषा कामाक्षी स्मितकन्दलेन कलुष स्फोटक्रिया चुञ्चुना
कारुण्यामृतवीचिका विहरण प्राचुर्यदुर्येण मां त्वन्मन्दस्मितकन्दलस्य नियतं कामाक्षि शङ्कामहे बिम्बः कश्चन नूतनः प्रचलितः नैषाकरश्रीकरः किञ्च क्षीरपयोनिधिः प्रतिनिधिः स्वर्वाहिनी वीचिका बिम्बो कोऽपि विडम्ब एव कुहन मल्लीमतल्लीरुचः दुष्कर्मार्कनिसर्गकर्कशमः सम्पर्कतप्तमिलत् पङ्कं शङ्करवल्लभे मम मनः काञ्चीपुरालङ्क्रिये अम्ब त्वन्मृदुलस्मितामृतरसे मन्त्वा विधूय व्यथाम् आनन्दोदयसौधशृङ्गपदवीम् आरोढुमाकाङ्क्षति नम्राणां नगराजशेखरसुते नाकालयानां पुरः कामाक्षी त्वरया विपत्प्रशमने कारुण्यदारः किरन् आगच्छन्तमनुग्रहं प्रकटयन् आनन्दबीजानि ते नासीरे मृदुहास एव तनुते नाथे सुधाशीतलः कामाक्षी प्रथमानविभ्रमनिधिः कन्दर्पदर्पप्रसूः मुग्धस्ते मृदुहास एव गिरिजे मुष्णातु मे किल्बिषं यं द्रष्टुं विगिते करग्रहौ मे शम्भुस्त्रपामीलितं स्वैरं कारयति स्म ताण्डवविनोद आनन्दिना तण्डुना क्षुण्णं केनचिदेव धीरमनसा कुत्रापि नानाजनैः कर्मग्रन्थिनियन्त्रितैरसुगमं कामाक्षि सामान्यतः मुग्धैर्द्रष्टुमशक्यमेव मनसा मूढस्य मे मौक्तिकं मार्गं दर्शयतु प्रदीप इव ते मन्दस्मितश्रीरियम् ज्योत्स्नाकान्तिभिरेव निर्मलतरं नैषाकरं मण्डलं हंसैरेव शरद्विलाससमये व्याकोचमम्भोरुहं स्वच्छैरेव विकस्वरैरुडुगणैः कामाक्षिबिम्बं दिवः पुण्यैरेव मृदुस्मितैस्तव मुखं पुष्णाति शोभाभरम् मानग्रन्थिविदुन्तु देनरभसात् आस्वाद्यमाने नव प्रेमाडम्बरपूर्णिमा हिमकरे कामाक्षि ते तत्क्षणम् आलोक्य स्मितचन्द्रिकां पुनरिमाम् उन्मीलनं जग्मुषीं चेतशीलयते चकोरचरितं चन्द्रार्धचूडामणिः कामाक्षी स्मितमञ्जरीं तव भजे यस्यात् विषामङ्कुरान् आपीनस्तनपानलालसतया निःशङ्कमङ्केशयः ऊर्ध्वं वीक्ष्य विकर्षति प्रसुमरान् उद्धामया शुण्डया सूनुस्ते बिसशङ्कयाशु कुहन दन्तावलग्रामणिः गाढाश्लेषविमर्दसम्भ्रमवशात् उद्दाममुक्ता गुण प्रालम्बे कुचकुम्भयोर्विगलिते दक्षद्विषो वक्षसि
या सख्येन पिनह्यति प्रचुरया भासा तदीयां दशां सा मे खेलतु कामकोटिहृदये सान्द्रस्मितां शुच्छटा मन्दारे तव मन्तरस्मितरुचाम् आत्सर्यमालोक्यते कामाक्षी स्मरशासने च नियतं रागोदयो लक्ष्यते चान्द्रीषु द्युतिमञ्जरीषु च महान् द्वेषाङ्कुरो दृश्यते शुद्धानां कथमीदृशी गिरिसुते अशुद्धा दश कथ्यता पीयूषं खलु पीयते सुरजनैः दुग्धाम्बुधिर्मथ्यते माहेशैश्च जटाकलापनिगडैः मन्दाकिनी नह्यते शीतांशुः परिभूयते च तमसा तस्मादनेतादृशी कामाक्षी स्मितमञ्जरी तव वचः वैदग्ध्यमुल्लङ्घते आशङ्के तव मन्दहासलहरीम् अन्यादृशीं चन्द्रिकाम् एकाम्रेशकुटुम्बिनी प्रतिपदं यस्याः प्रभासङ्गमे वक्षोजाम्बुरुहेन ते रचयतः काञ्चिद्दशां कोड्मलीम् आस्याम्बोरुगमम्बकिं च शनकैः आलम्बते फुल्लता आस्तीनाधरकान्तिपल्लवचये पातं मुहुर्जग्मुषी मारद्रोहिणि कन्दलस्वरशर ज्वालाबलिं व्यञ्जति निन्दन्ति घनसारहारवलय ज्योत्स्नामृणालानि ते कामाक्षी स्मितचातुरी विहरिणी रीतिं जगाहेतराम् सूर्यालोकविधौ विकासमधिकं यान्ति हरन्ति तमस् सन्दोहं नमतां निजस्मरणतः दोषाकरद्वेषिणी निर्यान्ति वदनारविन्दकुहरान् निर्धूतजाट्यानृणां श्रीकामाक्षि तव स्मितद्युतिमयी चित्रीयते चन्द्रिका कुण्ठीकुर्युरमीकुबोधघटनाम् अस्मन्मनोमाथिनीं श्रीकामाक्षि शिवङ्करा स्तव शिवे श्रीमन्दहासाङ्कुराः ये तन्वन्ति निरन्तरं तरुणिम सम्भेरमग्रामणी कुम्भद्वन्द्वविडम्बिनी सनतटे मुक्ताकुथाडम्बरम् प्रेङ्कन्तशरदम्बुदा इव शनैः प्रेमानिलैः प्रेरिताः मज्जन्तो मदनारिकण्ठसुषमा सिन्धौ मुहुर्मन्थरम् श्रीकामाक्षि तव स्मितांशुनिकराः श्यामायमानश्रियः नीलाम्बोदरनैपुणीं ततयितः निर्निद्रयन्त्यञ्जसा